श्री गणेशाय नमः। ॐ श्री पंचवदनाय अंजनेयाय नमः। ॐ अस्य श्री पंचमुख हनुमत्कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः। पंचमुख विराट हनुमान देवता। ह्रीं बीजं श्रीं शक्ति। क्रों कीलकम् क्रूं कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच। श्री गरुड उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम्। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम्। पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम्। जघानशरणं तत्स्यात् सर्वशत्रुहरं परम्। हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपदिष्टं तं सर्वाभरणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखम्। पक्षास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटे रूपशोभिताङ्गं। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहं परम्। शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले।
यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय दक्षिणमुखाय करालददनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरुडाडनाय सकललिषहराय स्वाहा ॐ नमो भगवते पञ्चदननाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुरः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम् कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् शरणं तत्स्यात् सर्वशत्रुहरं परम् हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम् खड्गं त्रिशूलं धत्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्
तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखं पक्षास्यमच्युतमनेकदीचित्रवर्ण अग्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय दक्षिणमुखाय करालददनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाडनाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुखहनुमत्वचं श्रेयःपारायणाय च पुरोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुर्रः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम् कवचं क्रैवस्त्राय फट् इति दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं
शूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपदिष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्रिश्रुतो मुखं पक्षास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय दक्षिणमुखाय करालदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाडनाय सकललिशहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुर्रः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम् कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानम् प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भृकुटिप्रविष्टम्
कुटिले क्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् जघानशरणं तत्स्यात् सर्वशत्रुहरं परम् हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपदिष्टं तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखं पञ्चास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय दक्षिणमुखाय करालदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाडनाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुखहनुमत्वचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुर्रः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम्
दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानमप्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानम् हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् शरणं तत्स्यात् सर्वशत्रुहरं परम् हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपदिष्टं तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखं पक्षास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदनाय दक्षिणमुखाय करालदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाडनाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमू हनुमत्वचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्र सीता प्रोक्तः सम्मुरः
श्रीगणेशाय नमः। ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः। ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः। पञ्चमुखविराट् हनुमान् देवता। ह्रीं बीजं श्रीं शक्ति। क्रों कीलकम् क्रूं कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम्। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम्। पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम्। शरणं तत्स्यात् सर्वशत्रुहरं परम्। हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपदिष्टं तं सर्वाभरणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखम्। पक्षास्यमच्युतमनेकदीचित्रवर्ण अग्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटे रूपशोभिताङ्गं। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहं परम्। शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर। हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिं हरिं कर्ताय
पञ्चददनाय दक्षिणमुखाय करालददनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चददनाय पश्चिममुखाय गरुडाडनाय सकललिषहराय स्वाहा। ॐ नमो भगवते पञ्चददनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ श्रीपञ्चमुख हनुमन्ताय आञ्जनेयाय नमो नमः। ॐ अस्य श्रीपञ्चमू हनुमत्कवचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुर्हः। श्रीगणेशाय नमः। ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः। ॐ अस्य श्रीपञ्चमुख हनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुख विराट् हनुमान् देवता। ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम् कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम्। शरणं तत्स्यात् सर्वशत्रुहरं परम्। हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपदिष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्।
शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा पञ्चदनाय दक्षिणमुखाय करालदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय हनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमू हनुमत्कवचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्र सीता प्रोक्तः सम्मुर्रः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुख हनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकं क्रूं इति दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोर
कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपदिष्टं तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्रिश्रुतो मुखम् पक्षास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय दक्षिणमुखाय करालदननाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरुडाननाय सकललिषहराय स्वाहा ॐ नमो भगवते पञ्चदननाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचं श्रेयःपारायणाय च पूर्वोक्तः श्रीरामचन्द्रसीता प्रोक्तः सम्मुर्रः श्रीगणेशाय नमः ॐ श्रीपञ्चवदनाय अञ्जनेयाय नमः ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमान् देवता ह्रीं बीजं श्रीं शक्ति क्रौं कीलकम् कवचम् क्रैवस्त्राय फट् इति दिग्बन्धः श्रीगरुड उवाच श्रीगरुड उवाच अथ ध्यानमप्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्
दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रमुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् शरणं तत्स्यात् सर्वशत्रुहरं परम् हात्वा पञ्चमुखं रुद्रं हनुमन्तं ययानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपदिष्टं तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमत्विश्रुतो मुखं पञ्चास्यमच्युतमनेकदीचित्रवर्ण अक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटे रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहं परं शत्रुसंहर मां रक्ष श्रीमन्नापदम् उद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिं हरिं कर्ताय स्वाहा ॐ नमो भगवते पञ्चदननाय पुरुहकविमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदनाय दक्षिणमुखाय करालदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाडनाय सकललिषहराय स्वाहा ॐ नमो भगवते पञ्चदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ श्रीपञ्चमुखहनुमन्ताय आञ्जनेयाय नमो नमः ॐ अस्य श्रीपञ्चमुख